तातु अवदक्षिणात्तातु अवचोद्ध्वात्तातु अवधरात्तातु सर्वतो मां पाहि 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 सर्वं तातु स्वाहा त्वं वाग्मस्त्वं जन्मयः त्वमानन्दम अंत किटुतारा చెవులకు పెద్ద చెవులకు వెళ్ళాలంటే మరి त्वं वाग्मस्त्वं जन्मयः అన్ని విధులు వినపడాలి మరి त्वं वाग्मस्त्वं जन्मयः त्वमानन्दम ब्रह्ममयः त्वं सच्चिदानन्दादित्यो योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयोऽसि स्वाहा त्वं वाग्मस्त्वं जन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्यो योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा जन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्यो योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा त्वं जन्मयः त्वमानन्दमयः त्वं ब्रह्ममयः त्वं सच्चिदानन्दादित्यो योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि स्वाहा सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्त्वसृष्टति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि पृच्छेति त्वं भूमिरापो नलो नलो नमः त्वं चत्वारि वा